Okay sir, try பண்ணு. ஆ ఓం శ్రీ మహాగణాధిపతయే నమః. శ్రీ మహాసరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. మమాగ్నేవర్చోభిహవే స్వస్తు స్వేంధానాస్తనవం విషేమ మహ్యన్నమంతాం ప్రతిశశ్చతస్రస్వయాధ్యక్షేణ ప్రతరాజగేమ మమ దేవాభిహవే సन्तు సర్వ ఇంద్రావంత వరుత విష్ణురగ్నిः మమ అంతరిక్షమరుగ మమస్తమఖ్యం వాతः పవతాం కామే అస్మిన్ మయి దేవా ద్రవిణమాజంతాం మయ్యాశీరస్వ మయి దేవహూతిः दैव्याहतारामनिषन्त पूर्वेरिष्टास्याम तनुवा सुवीराः मह्यं जगन्त मम यानि हव्यागतिः सत्या मनसो मे अस्तु येन मानिगाङ्गतमच्चनाहं विश्वे देवास अधिपवचदामि। देवीश्वरवीर्णः कृणोत विश्वे देवास रजध्वं माहास्महि प्रजगामातनभिर्मारधामद्विषते सोमराजन् अग्निरमण्यं मृदरदन्वरस्तारदद्भोगपाः परिवाहिनस्म प्रत्यञ्जायन्तनिगतः पुनस्ते मैषां दीप्तं प्रबधाविनेशत् धाता धातॄणां भवनस्य यस्पतिर्देवकं सवितारभ्यमातियाम् इमं यज्ञमश्विनो भा बृहस्पतिर्देवाः पान्तु यजमानं यद्धात् पुरव्यतान महिषश्चर्मयगो तदस्मिन् हवे पुरोहितः पुरुक्ष सनः प्रजायै हर्यश्च मृडयेन्द्रमानरीरिष मा परादाः येन सपत्ना अपदे भवन्त्विन्द्राग्निभ्यामोधामहेतान् वधव रुद्रा आदित्यामुपरिस्पृशम् अग्रञ्चेत्तारमधिराजमक्रन् अरवाञ्चमिन्द्रभवत हवामहे योगदिद्धनदितस्वदिद्याः इवन्न यज्ञाभिहवेजः स्वास्थ्य कर्म हरिवो मेदिनन्त्वा देवीं वाचवदलगन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा न मन्द्रे चमेर्जल्दः नाधेनुर्वागस्मानपसुष्ठदयितु अयं मुहूर्तः सुमुहूर्तोऽस्तु। सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् आनुकूल्यफलसिद्धिरस्तु। याः फलनीर्या अफला अपुष्पायाश्च पुष्पिनीः बृहस्पतिप्रसूतास्तान् मयि फलं मनोरथफलं पुत्रपौत्रप्रवर्धनम् यस्मात् तस्मात् शिवं ये स्यात् प्रगच्छ मे फलदानकल्पयुक्तसम्पूर्णसकलफलावाप्तिरस्तु। ॐ आचम्य ॐ केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ हृषीकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ सङ्कर्षणाय नमः ॐ वासुदेवाय नमः ॐ प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ पुरुषोत्तमाय नमः ॐ मधाक्षजाय नमः ॐ नारसिंहाय नमः ॐ अच्युताय नमः ॐ जनार्दनाय नमः ॐ उपेन्द्राय नमः ॐ हरये नमः ॐ श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः। देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा न मन्द्रे समार्जन्तः नाधेनुर्वागस्मानपतिष्ठदयितु अयं मुहूर्तः सुमुहूर्तोऽस्तु। सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् आनुकूल्यफलसिद्धिरस्तु। यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गला त्रिगः संस्मरणात् पुंसां सर्वतो जयमङ्गलं शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुजनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रिगुं स्मरामि। यत्र योगेश्वरकृष्णो यत्र वार्धो धनुर्धरः तत्र श्रीर्विजयोर्भोधर्ध्रुवाणि धर्मधर्मम स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजन्नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषामङ्गलं येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषां जगस्तेषां गतस्तेषां पराभवः येषामिन्देवरश्याम हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायण नमोऽस्तुते। श्रीलक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। शचीपुरन्दराभ्यां नमः। अरुन्धतीवहिष्ठाभ्यां नमः। श्रीसीतारामाभ्यां नमः। सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः। त्रिराचमेत। ओगु स्वाहा ओगु स्वाहा ओगु स्वाहा। विष्परिवृज्यासकृतविस्पृश्या यत्संयं बालिं पादौ प्रोक्षति शिरश्चक्षुषी नासिके श्रोत्रे अपमुपस्पृश्य। उत्तिष्ठन्तो भूतपिशाचाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्म समारभे। प्राणायामे विनियोगः। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तमः ॐ सत्यं ॐ दक्षवितर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ममापो ज्योतिरसमृतं ब्रह्म भूर्भुवः स्वरं। यजमा सर्वेषां यजमानानाम् उपात्तसमस्वृतिक्षकद्वारा श्री परमेश्वर उद्दिश्य श्री परमेश्वर प्रीत्यर्थं शुभाभ्यां विश्वेश्वरे मुहूर्ते श्री महाविष्णुराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे कृष्णागोदावर्योर्मध्यप्रदेशे लक्ष्मीनिवासगृहे समस्तदेवता ब्राह्मण हरिहर गुरुचरण सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन प्रभवादिशिष्टसंवत्सराणां मध्ये पराभवनाम संवत्सरे दक्षिणाजने ग्रीष्म ऋतौ आषाढमासे शुक्लपक्षे चतुर्थ पौर्णम्यां वासरः वासरस्ते अद्य वासरः सौम्यवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं ग्रहगुणविशेषणविशिष्टायां शुभतिथौ श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थम्।